अल्पं वाक्यं अर्थं तु अनन्तः अर्थः। यत् यत् नीतं प्रयत्नः क्रियते तत् तत् अर्थः तस्य वाक्यात् भवति। वाक्यं सूक्ष्मं भवति, अर्थः महान् भवति। अत एव भारवेः अर्थगौरवम् इति। शिलाशासनमपि केवलं कविद्वयमेव कथयन् कर्नाटकराज्ये वर्तते। इदानीमपि द्रष्टुं शक्यते। रविकीर्ति ऐहोल शासनमिति, ऐहोले इति कर्नाटकप्रदेशे वर्तते। ऐहोल इन्स्क्रिप्शन् तत्र वर्तते, शिलायाम् उट्टङ्कितं वर्तते। येनायोजि नवेश्म, येन आयोजि नव इष्म, नवेश्म नाम नूतनं गृहं, नूतन आलयः। येनायोजि नवेश्म स्थिरमर्थविदौ जिनवेश्म, जिनवेश्म जिनवेश्म। अत्र जैनदेवालयः येन कृतः स विजयतां रविकीर्तिः। रविकीर्ति राजा। कीदृशः रविकीर्तिः? कविताश्रित कालिदास भारविकीर्तिः। कालिदास भारवी कीर्तिः। कालिदास भारवी कवितानाम् आश्रयप्रदाता इति। इदानीमपि शिलायां तत् शासनं कर्नाटकराज्ये ऐहोल स्थाने भवद्भिः अस्माभिः द्रष्टुं शक्यते। कालिदासेन साकं केवलं भारवेः एव नाम वर्तते। येनायोजि नवेश्म स्थिरमर्थविधौ, स्थिरमर्थविधौ जिनवेश्म स विजयतां रविकीर्तिः। कविताश्रित कालिदास भारविकीर्ति। तादृशः महानुभावः भारवी। पंचमहाकाव्येषु प्रसिद्धम् अस्य महाकाव्यं किरातार्जुनीयम्। भारविः दाक्षिणात्यः काञ्चीपुरवासी। काञ्ची तस्य जन्मस्थानं। दामोदरः इति तस्य वास्तविकं नाम। तदनन्तरं भारवी नाम्ना प्रसिद्धः अयम्। आतपत्र भारविः इति तस्य, यदा कालिदासस्य वर्तते तद् दीपशिखा कालिदासः इति, तदा अस्यापि आतपत्रं वर्णितवान्, अतः आतपत्र भारविः इति नाम वर्तते। सप्तमशताब्दिः अस्य समयः। अनेन किरातार्जुनीय महाकाव्यम् 18 सर्गैः निबद्धम्। तस्मिन्नेव काले गुजरात् तत्र माघः शिशुपालवधं कृतवान्। द्वयोः साम्यम् अधिकं वर्तते इति मया सूचितमेव। द्वयानामपि कथा महाभारताश्रिता एव वर्तते। शिशुपालवधः अथवा किरातार्जुनीय। तत्र श्रीकृष्णस्य, अत्र शिवस्य, हरिहरयोः कथा वर्तते। श्रीशब्देनैव द्वावपि आरम्भं कृतवन्तः। कालिदासः सः माघः श्रियःपति श्रीमति शासितुं जगति इति आरम्भं करोति। अयं भारविः श्रियः कुरूणामधिपस्य पालनीम् इति श्रीशब्देनैव आरम्भं करोति।
प्रतिसर्गान्तश्लोकः लक्ष्मी शब्देन भारविः समाप्तिं करोति। माघः श्रीशब्देनैव समाप्तिं करोति। अयं लक्ष्मी शब्दे भारवी कथा विषयेपि महाभारताधारः, द्वावपि महाभारताधारः। लक्ष्मी शब्दः 18 सर्गेषु अंत्यश्लोके लक्ष्मी शब्दः 18 सर्गेषु सर्गान्तश्लोकः लक्ष्मी शब्दयुक्तः भवति। किरातार्जुनीयं किरातश्च अर्जुनश्च किरातार्जुनौ। किरातः किरातवेषधारी परमशिवः, अर्जुनः पाण्डवमध्यमः। किरातार्जुनयोः सम्बन्धी कथा यस्मिन् वर्तते तत् किरातार्जुनीयम्। अस्मिन् 18 सर्गाः सन्ति। यदा अरण्यवासे द्वैतवने पाण्डवाः द्रौपद्या सहिताः तत्र अरण्यवासं कुर्वन्तः एकं वनेचरं प्रार्थयन्ति, त्वम् हस्तिनापुरं गम्यत। तत्र दुर्योधनः कथं परिपालयति दृष्ट्वा आगत्य अस्मान् बोधयन्तु इति प्रार्थयति। सः वनेचरः ब्राह्मणवेषं धृत्वा हस्तिनापुरं गत्वा दुर्योधनपरिपालनां सर्वं दृष्ट्वा आगत्य धर्मराजाय निवेदयति। प्रथमसर्गे एवं वर्तते। किमर्थमित्येत् भवन्तः कदापि आगमिष्यन्ति इति धिया सः इदानीं दुर्योधनः न सुयोधनः सुपरिपालनं करोति। प्रजाभ्यः अधिकं शुल्कमपि न स्वीकरोति। यदि अधिकं टाक्सेस् कलेक्ट् क्रियते तदा प्रजाः शत्रवः भविष्यन्ति किल। प्रजानां कोपे राजा स्थातुं न शक्यते। अतः प्रजानां योगक्षेमं वहन् पुष्पे यदा भ्रमरः मधुनयति तादृशरूपेण किञ्चिदेव शुल्कम् अधिकं योगक्षेमं कुर्वन् वर्तते। तस्य परिपालनेन सर्वे अपि सन्तुष्टाः सन्ति इति आगत्य वास्तविकं रूपं सः निवेदयति। तदनन्तरं धर्मराजस्य अनुमत्या सः स्वगृहं गच्छति। तत् दृष्ट्वा तत् श्रुत्वा तेनोक्तं किल परिपालनं सम्यक् करोति। द्रौपदी उत्थाय कथयति, मानु అయిన నాడు వంగనిది మొక్కైన నాడు వంగనిది మానైన తర్వాత వంగుతుందా? यदि वृक्षं निष्कासितुमिच्छति यदि स्वल्पवयः तं निष्कासयितुं शक्यते। यदि बहुकालं भवति चेत् तद् वृक्षं निवारयितुं कष्टं भवति। अतः शीघ्रमेव यदि वृक्षस्य उन्मूलनं कर्तुम् इच्छति यदा सः बाल्यावस्थायामेव वर्तते तदा एव निष्कासनं करणीयं, नो चेत् कष्टं भवति। एवमेव दुर्योधनः अपि प्रजासु बद्धः वर्तते, तदा तं निष्कासयितुं कष्टं भवति। इदानीमेव निष्कासनं करणीयं। यदि बहुकालं सः स्थीयते चेत् शत्रवश्च मित्राः भवन्ति, अयमेव राजा इति कृत्वा। अतः शीघ्रं निवारणं कर्तव्यम्
ఇది ద్రౌపది ధర్మశాస్త్రస్లో వాక్యాన్ని ఉద్ధృత్య క్షత్రియైః శత్రుః నోపేక్షణీయః शीघ्रमेव तस्य उन्मूलनं करणीयं नो चेत् सः अस्मान् उन्मूलयति द्वावेव तत्र मार्गौ तस्य उन्मूलनं वा तेन वयम् उन्मूलनं करणं वा अतः यथा शीघ्रं धर्मराज 12 वर्षाणि अरण्यवासः इति वाक्यं दत्तमिति तत् मास्तु इदानीं चिन्ता यदि सः धार्मिकः अस्माभिः सन्मार्गेण गन्तव्यं यदि सः अधार्मिकः अधार्मिकस्य अधर्मेणैव शिक्षा भवति तदेव दातव्यं ముళ్ళును ముళ్ళుతోనే తీయాలి నేను ముళ్ళును పువ్వుతో తీస్తానండి అంటే వస్తుందా చెప్పండి ఇంపాసిబుల్ అసంభవం కంటకస్య నిర్మూలనం కంటకేనైవ కరణీయం కంటకస్య నిర్మూలనం పుష్పేణ కర్తుం న శక్యతే షటే శాఠ్యం సమాచరేత్ తదేవ ధర్మః यदि सः सत्पुरुषः वयम् अधिकसत्पुरुषाः भवामः यदि सः दुष्टः वयम् अधिकदुष्टाः भवामः तदेव धर्मः कथयति धर्मशास्त्रमपि एतदेव करोति शठे शाठ्यं समाचरेत् अतः धर्मराजा पुनः कथयामि 12 वर्षाणि अरण्यवासः 1 वर्षम् अज्ञातवासः मया वचनं दत्तं सत्यपालनं कर्तव्यम् एतत् सर्वमपि मास्तु इदानीं शीघ्रम् इतः हस्तिनापुरा गमनं तेन सह युद्धम् अस्मिन्नेव दिने इति हृदये यः पराभवाग्निः वर्तते ज्वलितं न हिरण्यरेतसं चयमास्कन्दति अग्निः वर्तते सभायां पूर्णसभायां भीष्मः वर्तते द्रोणः वर्तते कृपः वर्तते पञ्चपाण्डवाः सन्ति तेषां सम्मुखे एव द्रौपद्या वस्त्रापहरणं करोति तादृश अपमानः हृदये दाहयति तस्य हृदयं दाहयति तादृश पराभवम् अस्माभिः प्रतीकारम् अस्माभिः किमपि न कृतं तेन यदा शाठी अपहरणं क्रियते तेन सह युद्धं करणीयं वा न वा तादृशं दुष्टं निर्मूलनं कर्तव्यं वा न वा तदा भवन्तः सर्वे मस्तकानि अधो निक्षिप्य किमपि न कृतवन्तः इदानीं यदि सः राजा भवति एवमेव स्थीयते चेत् तदा गत्वा तं निर्मूलनं कर्तुं कष्टं भवति हे धर्मराजा वृथा समययापनं न कर्तव्यम् इदानीमेव गन्तव्यम् आलस्यात् अमृतं विषम् यदि आलस्यं क्रियते चेत् अमृतमपि विषं भवति दट्स् आल् अद्यैव एवं रूपेण यदा हे धर्मराजा भवान् हस्तिनापुरे कीदृशः आसन् प्रातःकाले सर्वे मागधाः आगत्य गानं कुर्वन्तः तव प्रबोधं कुर्वन्तः आसीत् शय्यातः इदानीमत्र शृगालाः नक्कलु प्रातःकाले आगत्य तव निद्राभङ्गं कुर्वन्ति तदा भीमः कथमासीत् इदानीं कथं वर्तते एवं वर्तते अर्जुनः तत्र कथमासीत् इदानीं कथं वर्तते सुकुमारशरीरौ एतौ द्वौ अपि नकुला सहदेवौ माद्रीसुतौ सुकुमारौ
तत्र हंसतूलिका तल्पे शयनं कुर्वन्तः आसन् इदानीं कर्क पर्वताग्रेषु शयनं कुर्वन्ति। त्वम् एतत् सर्वं दृष्ट्वापि प्रतीकारं करणीयमिति आलोचनापि भवतां हृदये नागमिष्यति वा धर्मराज? त्वं क्षत्रियो वा न वा? मम सन्देहः भवति। यदि क्षत्रियः राजा भवति चेत् तस्य पत्न्याः स्वसम्मुखे अपनिन्दा भवति चेत् एवमेव स्थीयते वा? मौनमुद्रां त्यज धर्मराज, नय आयुधं, प्रतीकारम् इदानीमेव करणीयं। समयं वृथा समययापनं मास्तु, गन्तव्यं शीघ्रमिति। हृदये यः अपमान अग्निः सः शरीरं दहनं कुर्वन् आसीत्। सा अग्निवाक्यानि, फैरी स्पीच, अग्निसदृशीं भाषां प्रयुक्तवती। यदा सा समाप्ता, एतत् प्रथमसर्गः, केवलं वनेचरकथनं। तदनन्तरं द्रौपद्याः उक्तिः। प्रथमसर्गः समाप्तिं गच्छति। द्वितीयसर्गः, भीमः उत्थाय, हे भ्रातः, द्रौपद्या यदुक्तं बृहस्पतिरपि एवं युक्तियुक्तं न भाषितुं शक्यते। अपि वागधिपस्य दुर्लभं। वागधिपः बृहस्पतिः, तस्यापि दुर्लभं एतादृशवाक्यं, तादृशवचनं द्रौपद्या उक्तम्। अवश्यं करणीयं तदेव। अस्माभिः समययापः, कालयापनं न कर्तव्यं, तदनन्तरं कष्टं भवति। इदानीमेव अधिकं कालः गतः, तस्मिन् दिने एव तत्रैव युद्धं करणीयमासीत्। किन्तु भवन्तं दृष्ट्वा वयं यद्यपि कोपयुक्ताः आसन्, तत् सहनं कृतवन्तः। इदानीं सहनं नास्ति धर्मराज। अहं तु गदां नीत्वा अद्यैव हस्तिनापुरं गच्छामि। दुर्योधनं मारयामि, दुःशासनं च मारयामि, अन्यान् 100 कौरवान् अपि मारयामि। यः कोऽपि वा तत्र आगमिष्यति, तान् सर्वान् अपि अहम् एकः एव इति भीमः अपि गदाम् उत्थाय, गच्छामि अग्रज, अहं तु गच्छामि इत्युक्तवान्। अर्जुनः अपि गाण्डीवं नीत्वा भ्रातरम् अनुसर्तुं, तदा धर्मराजः उत्थाय सहसा विदधीत न क्रियाम्। अविवेकः परमापदां पदं वृणते हि विमृश्यकारिणं गुणलुब्धाः स्वयमेव संपदः। हे भ्रातः, हे अनुजा, तया उक्तं, त्वया उक्तं, शास्त्रसम्मतम् उक्तं। किन्तु एषः समयः समीचीनः नास्ति। अस्माभिरेव वचनं दत्तं किल, तत् स्वीकृतं किल। 12 वर्षाणि अरण्यवासः, 1 वर्षम् अज्ञातवासः इति अङ्गीकृतम् अस्माभिः। तादृशवचनस्य भङ्गः, सत्यस्य भङ्गः न करणीयः। किञ्चित् कालं प्रतीक्षामः। तावत्पर्यन्तं तस्य मित्राण्यपि शत्रवः भविष्यन्ति। सर्वेषां दुर्योधनशत्रूणां राज्ञां साहाय्यं नीत्वा, वयं 5 न, दुर्योधनस्य ये शत्रवः सन्ति
ते सर्वे अपि अस्माकं मित्राणि भवन्ति। किञ्चित् कालं ददामः तस्मै कृते, अहङ्कारपूरितः सः दुष्टानि कर्माणि अवश्यं करोति, सर्वे प्रजाः तस्य व्यतिरेकिनः भविष्यन्ति, तावत्पर्यन्तम् अस्माभिः प्रतीक्षा करणीयं। सहसा भारविः कथयति, सहसा विदधीत न क्रियाम् अविवेकः परम् आपदां पदम् वृणुते हि विमृश्य कारिणं गुणलुब्धाः स्वयमेव संपदा। हे अनुजा, त्वया युक्तं सत्यमेव, किन्तु समयपालनं, शुभसमयस्य कृते अस्माभिः तत्कृते तावत्पर्यन्तम् अस्माभिः अत्रैव स्थातव्यं। 12 वर्ष वनवासः अस्माभिः करणीयः एव, 1 वर्षम् अज्ञातवासः अस्माभिः करणीयः, तदा एव प्रजाः अस्मान् विश्वसन्ति। यदि अस्माकं वचनं वयमेव न कृत्वा गच्छामः चेत् प्रजाः अरे धर्मराजा अपि सत्यं न पालितवान्, प्रथमं 12 वर्षाणि अरण्यवासः, 1 वर्षम् अज्ञातवासम् इति अङ्गीकृतं, किन्तु मध्ये एव आगतमिति प्रजाः अस्माकं शत्रवः भविष्यन्ति। मया श्रुतम् अन्ये राजानश्च तेन अन्तः शत्रुता वर्तते। यदि समयः दीयते चेत् सर्पः कदा वा कदा तस्य स्वभावं प्रदर्शयति एव। दुर्योधनः सर्पसदृशः, अवश्यम् अन्येषाम् अपकारं करोति, तदा सर्वे शत्रवः भविष्यन्ति। यदि ते अस्माकं पक्षे आगमिष्यन्ति वयं बलवन्तः भवामः। अतः ये अनुजाः किञ्चित् कालं समयपालनं। तदा भीमः अर्जुनः भवान् क्रियतां समयपालनं, वयं तु गच्छामः हस्तिनापुरम्। द्रौपदी उक्तवती शुभं भवतु, गम्यतां गम्यतां, विजयं वा वीरस्वर्गं वा। एवं नपुंसकरूपेण अत्र स्थितिः अस्माकं युज्यते वा इति सा वारं वारं प्रेरेपयति तान्। धर्मराजः किं कर्तव्यता विमूढः। तत्र प्रश्नः, भीमार्जुन नकुल सहदेवाः उत्तमाः वा, लक्ष्मण भरत शत्रुघ्नाः उत्तमाः वा। तस्य रामस्यापि सोदराः सन्ति, अत्र धर्मराजस्यापि सोदराः सन्ति। ते अपि भ्रातृवचनं श्रुतवन्तः त्रेतायुगे। अस्मिन् द्वापरयुगे अपि एते अपि भ्रातृवचनं। केते श्रेष्ठः? एतेषु केते श्रेष्ठाः? लक्ष्मण भरत शत्रुघ्नाः वा, भीमार्जुन नकुल सहदेवः वा? केते श्रेष्ठाः? एते एव श्रेष्ठाः। तत्र रामः, रामा इन् याक्षन्, दट्स् आल्, धर्ममूर्ति, याक्षन् इन् धर्म, दट्स् आल्। यदि कोऽपि प्रतीकारं करोति तस्य उपरि बाणं त्यजति, समयपालनं न करोति। नाम वीराग्रकेसरिः रामः, अतः ते अनुजाः तस्य वाक्यं श्रुतवन्तः। स्वाभाविकमेव, किमर्थमित्युक्ते सः वीर्यवान् पराक्रमवान्। अत्र धर्मराजः किमपि पराक्रमं नास्ति, तस्य वाक्यं श्रुतवन्तः इति एते एव उत्तमाः। यद्यपि अग्रजः बलवान् न, तथापि तस्य वाक्यं श्रुत्वा 12 वर्षाणि अरण्यवासं, 1 वर्षम् अज्ञातवासं, तावत्पर्यन्तं अन्तः अवमानाग्निः दह्यति तावदपि सहनं कृतवन्तः। एते उत्तमः। ते अवश्यं शृण्वन्ति। किमर्थं चेत् रामः पराक्रमी, बलवान्। यदि लक्ष्मणः भरतो वा शत्रुघ्नो वा किमपि रामस्य विपरीततया कथयन्ति, रामः तत्क्षणमेव तेषां करोति, सः प्रतीकारं करोति, तादृशशक्तिः वर्तते।
धर्मराजस्य तादृशशक्तिः नास्ति। भीमः पराक्रमः, अर्जुनः अत्युत्तमः धनुर्धारी। धर्मराजस्य धनुः कथं स्थापनीयमिति न जानाति, गदां कथं, जूदं नाम करोति, किन्तु धनुः कदा करणीयं, गदा कथम् इति न जानाति एव। केवलं सत्यं सत्यं, धर्मः धर्मः धर्मः, तादृशः अग्रजः इति कृत्वा अनुजाः तस्य वाक्यं श्रुतवन्तः। अतः एते श्रेष्ठाः। लक्ष्मणभरतशत्रुघ्ना अदपि एते भीम अर्जुन नकुल सहदेवाः उत्तमाः। यद्यपि अग्रजः बलहीनः, एते उत्तमाः भवन्ति। ते तु अवश्यम् उत्तमैः भवितव्यं, नो चेत् लक्ष्मणोपरि सः बाणं त्यजति एव। रामायण अन्ते उत्तरकाण्डे देशबहिष्कारं कृतवान् लक्ष्मणं। धर्म इन् याक्षन्, नाट् इन् याक्षन्, ओवर् याक्षन्। भार्यामपि देशबहिष्कारं करोति, अनुजमपि लक्ष्मणं देशबहिष्कारं। किन्तु धर्मराजः तादृशः नास्ति। शत्रुरपि यः कथयति अयं मम मित्रमेव, वयं पञ्च इति न, वयं 5,000 इति कथयति। यदि परस्परयुद्धे भवति चेत् वयं 5 ते 100, किन्तु अन्येन सह युद्धः भवति चेत् वयं 5,000। धर्मराम पृच्छति कति अनुजाः सन्ति, सः कथयति 5,100। न केवलं 4 इति कदापि न कथयति, वयं 5 भ्रातरः इत्यपि न कथयति, 5,100 भ्रातरः वयं। भीमं यदा अर्जुनं यदा तदा दुर्योधनं दुःशासनमपि प्रेम करोति सः। समशत्रौ च मित्रे च तथा मानावमानयोः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिः मौनी सन्तुष्टः येन केनचित् अनिकेतः स्थिरमतिः भक्तिमान् मे प्रियो नरः। यानि लक्षणानि सन्ति तानि सर्वाण्यपि धर्मराजे वर्तते। तस्य प्रियं नास्ति, अप्रियं नास्ति। यदा अर्जुनः भीमः तस्य अनुजः, तदैव दुर्योधनः दुःशासनः अपि मम अनुजाः इति कथयति। तादृशः महानुभावः धर्मराजः। इदानीम् अर्जुनः भीमः उक्तवन्तः वयं तु गच्छामः। यदा गजः मदयुक्तः गजः स्वेच्छया भ्रमणं करोति तदा भीमः इदानीं सञ्जातः। द्विरदं यदा गजं सान्त्वयितुं प्रयत्नः क्रियते तदा धर्मराजः गजसदृशं भीमं सान्त्वयितुं, हे भीमा त्वया यदुक्तं तत् सत्यं, द्रौपद्या यदुक्तं तत्तु परमसत्यं, किन्तु अस्माभिः वचनं दत्तं, ते कथितवन्तः तव वचनं तवास्तु, वयं तु गच्छामः। अदृष्टवशात् तत् वर्तते किल, फैनल्ली तत् अदृष्टं। वेदव्यासः आगतः। व्यासः आगतः नाम मूलपुरुषः। कौरवाणां पाण्डवानां च कुरुवंशस्य तदा किं सञ्जातं, पुत्रः एव नास्ति, राजपुत्रः नास्ति, राजा अपि नास्ति। केवलं तस्य विधवाः स्त्रियः सन्ति। तासु नियोगरूपेण पुत्रोत्पादनं करणीयमिति चेत् एषः वेदव्यासः एव दयां दत्तवान्। अत एव कुरुवंशः वा पाण्डववंशो वा वर्तते। मूलपुरुषः कौरवपाण्डवानां स्थित्यै मूलपुरुषः महाभारतकर्ता। अचतुर्वदनो ब्रह्मा द्विबाहुरपरो हरिः अभाललोचनः शम्भुः भगवान् बादरायण।
वेदव्यासः नाम त्रिमूर्तिस्वरूपः। सः आगतवान्, सर्वेपि सर्वं विस्मृतवन्तः। तात आगतः इति सर्वेपि आगत्य तस्य पादयोः पतित्वा दयां प्रदर्शितं भवतः। वयम् अरण्ये स्मः इति अस्मान् चिन्तयित्वा, हे वेदव्यास, भवान् आगतः, भवदागमनेनैव अस्माकं कष्टानि सर्वाणि गतानि। भवदागमनं सूचयति अस्माकं शुभं भवति इति तस्य अर्घ्यपाद्यादिविधिना आतिथ्यं विधाय उत्तम आसने उपवेश्य अतिथिसत्कारं कृत्वा सेवां कृत्वा द्रौपद्या सह पञ्चपाण्डवाः तत्रैव स्थित्वा किमपि अमृतं भवद्मुखात् श्रोतुमिच्छामः। भवतां वाक्यम् अमृतमेव, श्रवणयोः अमृतं भवति, श्रवणपेयं भवति, श्रवणैः पातुं शक्यते। वेदव्यास किमपि उपदेश्यताम्, अमृतं दीयताम्। वयं कष्टे स्मः, बाधायां स्मः, सुखं दीयतां किमपि उक्त्वा इति पञ्चपाण्डवाः द्रौपदी च विनयेन प्रार्थितवन्तः। शरत्कालचन्द्र इव वेदव्यासः तृतीय सर्गः विराजते आसने उपविश्य फेस इज द रिफ्लेक्शन ऑफ द थॉट्स। यदि अन्तः मालिन्यं भवति चेत् मुखं मलिनं भवति। तस्य अन्तः मालिन्यमेव नास्ति, दुष्टचिन्तनमेव नास्ति, सर्वदा सत् चिन्तनं, सत् सत् सत्, दुष्ट चिन्तनमेव नास्ति। अतः तस्य मुखं शरत्कालचन्द्र इव राराजते इति भारविः कथयति। तादृशं महान्तं दृष्ट्वा पञ्चपाण्डवाः द्रौपदी च अरण्य आगमनात् पूर्वं वयं सुखेन तत्र स्मः, एतावत्पर्यन्तं कष्टम् अनुभूय अद्य भवताम् आगमनेन एतत् अरण्यं न, एतत् हस्तिनापुरं सञ्जातं तात उच्यताम्। किं करणीयं, कथम् अस्माकं कष्टात् मुक्तिः भवति? तदा सः कथयति, अस्माकं शक्तिः न भवति, पारमार्थिकशक्तिः। तपः कृत्वा भगवतः सकाशात् अस्त्रशस्त्राणि संस्थाप्य यदि वयं प्राप्नुवामः तदा अवश्यं विजयम् अनुभवामः। धर्मराज, अस्माकं समयः वर्तते, इदानीं केवलं वर्षद्वयमेव सञ्जातं, 10 वर्षाणि सन्ति। अतः मुख्यतया अस्माकं युद्धस्य युद्धनायकः, कथानायकः नरः वर्तते। नारायणः तस्य पृष्ठतः भवति, नारायण एव नरं तत्र स्थापयित्वा युद्धं करोति। अतः तेन बलशालिना भवितव्यं, नारायणसदृशेन भवितव्यम्। अतः श्वः एव सः हिमालयं गच्छतु। परमशिवोऽपि तत्र तपः कृत्वैव पार्वतीं प्राप्तवान्। तपसः योग्यं स्थानं हिमालयं भवति। काञ्चीस्वामी चन्द्रशेखरेन्द्र सरस्वत्यापि उक्तं, श्रीशैलमेव तपः कर्तुं योग्यं स्थानं वर्तते। काञ्ची मास्तु, श्रीशैलं, तत्रापि देवालये न, पालधारा पञ्चधारा तत्र स्थीयते चेत् मनसः एकाग्रता भवति। तत्र वर्तते क्षीरधारा इति, शर्करधारा इति, पालधारा पञ्चधारा इति। तत्र स्थीयते चेत् मनसः सन्तोषः भवति। यादृशमपि कष्टं भवति चेदपि तत्र गत्वा स्थीयते चेत् एकस्मिन्नेव क्षणे शान्तिं प्राप्नुमः। तादृशः स्थानमहिमा वर्तते।
अतः चंद्रशेखरेन्द्र सरस्वतिना नडिचे दैवं तेन उक्तम् अत्र तपः करणीयं मया अत्र स्थातव्यमिति तस्य अभिलाषा आसीत्। एवमेव हिमालयः अर्जुन त्वया तत्र गन्तव्यं। शिवः अपि तपः कृत्वा पार्वतीं तत्रैव प्राप्तवान्। तत्र तपसकरणेन अस्माकं वरसिद्धिः भवति। स्वप्रभाते एव किमर्थं कालयापनम् अत्रतः यात्रा प्रारभ्यतां तत्र गम्यतां यावत् परमशिवस्य अनुग्रहः प्राप्तिर्न भवति तावत्पर्यन्तं तपः करणीयम्। एकस्मिन् दिनम् एकपक्षः एकमासः एकवत्सरः इति न, यावत्पर्यन्तं शिवः आगत्य हे अर्जुन भवतः एतत् अस्त्रं ददामि विजयं भवति इति यावत्पर्यन्तं परमशिवः वरं न ददाति तावत्पर्यन्तं तपः करणीयम् इति वेदव्यासः उक्तवान्। प्रभाते ब्राह्मी मुहूर्ते उत्थाय पंचमसर्गात् हिमालयनगरगमनं हिमालयनगगमनं नगरं नगं नाम पर्वतं न गच्छति इति नगः कुत्रापि न गच्छति तत्रैव स्थीयते नगं द्वैतवनात् हिमालयनगरवर्णनम् अत्रैव द्वैतवनम् एतद्वरं द्वैतवनात् इदानीम् अर्जुनः एकः एव हिमालयनगरं गच्छति। हिमालयनगरवर्णनं हिमालयनगरप्राप्तिः नाम षड् ऋतूनां वर्णनम्। एकसंवत्सरयात्रा अत्रतः षड् ऋतूनां वर्णनं सूर्योदयवर्णनं सूर्यास्तमयवर्णनं समुद्रवर्णनं नगरवर्णनं पंचम षष्ठम सप्तम एवमेव वर्णनं करोति। तत्र गतवान् तत्र दृष्टवान् कुत्र तपः करणीयं तपः कर्तुं योग्यं भवेत्। तादृशं स्थानं सम्प्राप्त्वा तत्र प्रथमं व्याघ्रचर्म ततः पूर्वं दर्भाः प्रथमं दर्भाः दर्भोपरि व्याघ्रचर्म ततः वस्त्रं स्थापयित्वा उपविश्य परमशिवं ध्यानं कर्तव्यमिति चिन्तितवान्। सः परमशिवः एव अन्यरूपं धृत्वा आगतवान्। तं नमस्कृत्य अहं परमशिवाय तपः कर्तुम् इच्छामि हे महोदय अतः तन्मन्त्रं भवान् उपदेश्यत। सः मन्त्रोपदेशं कृतवान्। परमशिव अनुग्रहपर्यन्तं मम तपः अभङ्गतया निर्विघ्नतया भवतु इति पद्मासने उपविश्य मनः संयम्य तपः करोति स्म। तस्य तपसः भङ्गं कर्तुम् अप्सरसः आगताः किन्नराः आगताः किंपुरुषाः आगताः गानं कुर्वन्तः केचन नाट्यं कुर्वन्तः। वसन्त ऋतुः वर्तते किन्तु निश्चलतया दशम एकादश द्वादश सर्गाणि त्रयोदश सर्गाणि एकमेक वर्णनं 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 पंचदश सर्गाणि तपः कुर्वन् आसीत्। तथा परमशिवः चिन्तितवान् मया वरं दातव्यमेव सम्यक् तपः करोति किन्तु परीक्षां कृत्वा ततः वरं ददाति इति किरातवेषं धृत्वा तत्र आगतः। ततः मूकासुरः इति राक्षसः सूकररूपं धृत्वा तत्र आगतः। सूकरः नाम वराहः वराहरूपं धृत्वा शिवेन प्रेषितः सः वराहरूपं धृत्वा आगत्य तत्र भूमिम् उत्खापयन् दीर्घाणि दीर्घाणि स्वराणि
कुर्वन् आसीत् तदा तपसः भङ्गः सञ्जातः। अरे कोऽयं सूकरः किमर्थमत्र आगतः, मम तपोभङ्गं किमर्थं करोति, अयं तपः कर्तुम् इच्छति, वारं वारं शब्दं कुर्वन् ध्वनिं कुर्वन् तस्य तपसः निष्ठाभङ्गं कुर्वन् आसीत्। एतं सूकरमहं मारयामि इति कृत्वा गाण्डीवं नीत्वा एकं बाणं संस्थाप्य सूकर उपरि तं बाणं त्यक्तवान्। तावत्पर्यन्तमेव अयं किरातरूपी किरातेनापि एकं बाणं त्यक्तं। तस्य सूकरस्य एकपार्श्वतः अर्जुन अस्त्रः, अन्यपार्श्वतः शिवस्य अस्त्रः। सः किरातः आगतवान्, अर्जुनोऽपि तत्र मम बाणेनैव संवृतः इति अर्जुनः उक्तवान्। हे न, षोडशसर्ग, तव बाणेन न, मम बाणं प्रथमम् आगतं, पश्यताम् इति किरातः संवादः। 17 सर्गः किरातः कथयति मम बाणेनैव सूकरः मृतः। अर्जुनः कथयति न न, मम बाणं प्रथमम् आगतं, मम बाणेनैव प्रथमम् आगतः। तदा अर्जुनः कोपेन युक्तः, अरे त्वं कः, अत्र किमर्थम् आगतः? अहं पाण्डवमध्यमः तपः कुर्वन् आसीत्, मम तपो भङ्गं करोति इति कृत्वा मया तस्य हत्या कृता। तव कः, तव किमर्थं त्वया हननं कर्तुम् इच्छसि? तत्र अवकाशः एव नास्ति इति यदा कोपेन युक्तः संवादं कृतवान् आसीत्, तदा परमशिवः दृष्टवान् अयं समर्थः वरान् प्राप्तुं। यत् पाशुपतास्त्रं वर्तते, पशुपतिः अहं। पशवः नाम अज्ञानिनः, जन्तवः इति न, अज्ञानिनः। यदा पशूनां ज्ञानं न भवति तथा वयं सर्वेपि पशवः एव, पशुतुल्याः एव, पशुवदेव आचरणं कुर्मः किल। यदा पशुः करोति तदेव वयं कुर्मः। अतः वयं सर्वे पशवः। अस्माकं पतिः परमशिवः, पशुपतिः। पाशुपतास्त्रं दातुम् अहमिच्छामि। किमर्थमिच्छेत् अयं नरः लोक बाधा भार निरासार्थमेव अयम् अवतीर्णः। अस्मै पाशुपतास्त्रं दातव्यम् इति चिन्तयित्वा स्ववास्तविकं रूपं प्रकटीकृतवान् परमशिवः। तं दृष्ट्वा तस्य पादयोः पतित्वा, किं कृतं मया? मम आराध्यदेवः, अस्माकम् अभिमतदेवः, सर्वलोकानां वशङ्करः शङ्करः, तादृशेन शङ्करेण सह वाग्युद्धं कृतं मया। अतः हे शङ्कर, अज्ञानेन मया उक्तं यत् तत्सर्वमपि क्षमध्वम् इति तस्य पादयोः पतित्वा करचरणकृतं वा कर्मवाक्कायजं वा श्रवणनयनजं वा मानसं वापराधं विहितम् अविहितं वा सर्वमेतत् क्षमस्व शिव शिव करुणाब्धे श्री महादेव। करुणासागरः त्वम्। अहं तु तव पुत्रः यदा अपराधं करोति पिता कोपं न प्रदर्शयति। मम पुत्रः इति ममकारेण प्रेम्णा तस्य अपराधमपि सहति। अतः त्वयापि मम अपराधं सोढव्यं। परमशिव, अज्ञानेन मया कृतम्। अजानन् भवन्तं किरातमिति मत्वा तादृशानि वाक्यानि मया प्रयुक्तानि।
क्षन्तव्योऽयम् इति तस्य पादयोः पतित्वा प्रार्थनां कृतवान्। तदा सन्तुष्टः परमशिवः अहं पाशुपदास्त्रं दातुमेव अत्र आगतोऽस्मि। किमर्थमित्येत् भवता कठिनं तपः कृतं, कठिनतपः, तपसः फलप्राप्तिः वरप्राप्तिः भवति। पाशुपदास्त्रस्वीकरणे त्वमेव योग्यः वर्तते। लोकभार अपहरणं तत् भवता करणीयम्। अस्मिन् प्रपञ्चे बहवः राक्षससदृशाः राजानः सन्ति। तान् सर्वान् अपि निर्मूलय अर्जुन। तदर्थम् अहं पाशुपदास्त्रं ददामि। किरातरूपेण परमशिवेन यदा पाशुपदास्त्रं दत्तं, पाशुपदास्त्रं नाम यत् लक्ष्यीकृत्य अस्माभिः अस्त्रं त्यज्यते अवश्यं तत् नश्यत्येव। तादृशं पाशुपदास्त्रम्। अन्यानपि अस्त्रान् ददामि इति दत्वा, अर्जुन इदानीं त्वया एतत् स्थानं त्यक्त्वा भवतः द्वैतवनं गन्तुं शक्यते, तव विजयप्राप्तिः भवति इति परमशिवस्य अनुग्रहं प्राप्य अर्जुनः पुनः द्वैतवनं प्रविशति। किरात अर्जुनयोः कथा तपः संवत्सराणि यावत्, एकस्मिन् दिनः न। 6 ऋतवः व्यतीताः नाम एकसंवत्सरः सञ्जातः। 6 ऋतूनां वर्णनं वर्तते, नदीवर्णनं वर्तते, अतः बहु संवत्सराणि यावत्। पुनः त्वं गम्यतां, यथा समये यथा धर्मयुद्धं कुरु, अवश्यं विजयः प्राप्यते। भूभारहरणं तत् मम कर्तव्यं, परमशिवस्य कर्तव्यं तदेव त्वया करणीयम् इति वरं प्रददाति। तेन वरेण किरातार्जुनीयकाव्यं मङ्गलाशासनेन नाम अर्जुनस्य विजयः भवति, कौरवाणां विनाशः भवति इति भावि विजयसूचकमङ्गलवाक्येन मङ्गलाशासनेन किरातार्जुनीयं समाप्तिं गच्छति। बहूनि श्लोकानि सन्ति अर्थगौरवसूचकानि। प्रथमं तु एकमुक्तं, सहसा विदधीत न क्रियं, प्रसिद्धः श्लोकः। भारवी नाम एतदेव श्लोकः सर्वेषां हृदयेषु आगमिष्यति। सहसा विदधीत न क्रियाम् अविवेकः परम् आपदां पदम् वृणते हि विमृश्यकारिणं गुणलुब्धाः स्वयमेव संपदा। लक्ष्मीरपि तस्यैव भवति यः विमर्शं कृत्वा एवं करणेन किं भवति, तत्करणेन किं भवति इति विमृश्य करोति, तस्य विजयप्राप्तिः भवति। तथैव इंకొక శ్లోకం ఉంది, శుచి భూషయతి శ్రుతం వపుః ప్రశమస్తస్య భవతి అలంక్రియా ప్రశమాభరణం పరాక్రమః స నయాపాదిత సిద్ధిభూషణః इति मुक्तपदग्रस्तं श्लोकमेतत्। शरीरस्य अलङ्कारः कः इति चेत् शुचि, पवित्रता। पावित्र्यमेव शरीरस्य अलङ्कारः। यः पवित्रवान् भवति, पवित्र आचरणं करोति, पवित्रम् अन्तः मनसापि यः चिन्तयति, पवित्रचिन्तनं, पवित्रकरणं, पवित्रकथनं, तदेव तस्य अलङ्कारः भवति। शुचि भूषयति श्रुतं वपुः। तदनन्तरं किमित्येत् प्रशमः, शान्तिः अपेक्षते। प्रशमः तस्य भवति अलङ्क्रिया। प्रशमाभरणं पराक्रमः। पवित्रता
शान्तिः तस्य पराक्रमः अलङ्कारः भवति। यदि अलङ्कारः भवति चेत् विजयः भवति इति सर्वत्रापि अर्थगौरवयुक्तान् श्लोकान् महायमकमिति एकः श्लोकः वर्तते। महायमकमिति एकमेव पादं सर्वं श्लोकं चतुर्भिः पादेष्वपि अयमेव पादः भवति। सः महायमकमिति। चित्रकाव्यानि बहूनि लिखितानि। एकाक्षरबन्धः द्व्यक्षरबन्धः सर्वाण्यपि तेन तत्र वर्णितानि वर्तन्ते। तत्र अनुसूत्र सर्वेषां शास्त्राणामपि परिचयं दत्तं तेन। व्याकरणशास्त्रविषये अपि अनुसूत्रपदन्यास सद्वृत्तिः सन्निबन्धना शब्दविद्येव नो भाति राजनीतिः अपस्पशा। राजनीतिः अपि पस्पशं विना, पस्पशं नाम महाभाष्ये पस्पशान्निकं वर्तते। तदपि तः व्याकरणशास्त्रं तर्कशास्त्रं सर्वाणि धर्मशास्त्राण्यपि अयम् उट्टङ्कयति। प्रवीणः अयम्। अर्थगौरवस्य कृते अन्यः न भवति। तदा एकः श्लोकः वर्तते। द्रौपद्याः वचनं कथं वर्तते इति कथयन् सः कथयति। स्फुटता नपदैरपकृता न च न स्वीकृतमर्थगौरवम् इति द्रौपदीवचनानां यत् उक्तं तत् भारवी श्लोकेषु सर्वत्र वर्तते। सर्वत्रापि स्फुटता सन्ति, स्फुटवाक्यानि। नाम तत्र अर्थस्य कृते सन्देहः न भवति इति तत्र अत एव भारविः बृहत् महाकाव्यमिति। लघुमहाकाव्यानि सन्ति, बृहत् रघुवंशं लघुमहाकाव्यं भवति। नाम अति सरलं कठिनं नास्ति। किन्तु भारविविषये अर्थचित्रं यदा चित्रकाव्यानि भवन्ति तदा तस्य अर्थं ज्ञातयितुं किञ्चित् प्रयत्नः करणीयः भवति। तत्र 18 सर्गाणि सन्ति इति मया प्रथममेव उक्तम्। 18 प्रथमसर्गे पुनरेकवारं कथयामि। अरण्यवासं कुर्वन्तः पञ्चपाण्डवाः द्रौपदीसहिताः द्वैतवने वनेचरमाहूय दुर्योधनपरिपालनं ज्ञातुं प्रेषयन्ति। सः आगत्य दुर्योधनपरिपालनापद्धतिं बोधयति। प्रथमसर्गः। तदनन्तरं द्रौपदी अपि कथयति। तदपि प्रथमसर्गः। द्वितीयसर्गे युधिष्ठिरभीमसंवादः। तत्र शिशुपालवधेपि उद्धवबलरामसंवादः तत्सदृशमेव सदृशं। भीमः युद्धं करणीयमिति, युधिष्ठिरः इदानीं न करणीयं, तस्य समयपालनमिति। उद्धवसदृशः युधिष्ठिरः धर्मराजः, बलरामसदृशः भीमः। तत्र साम्यं वर्तते। अन्ते द्वितीयसर्गे अन्ते एव व्यासः आगमिष्यति। तदनन्तरं तृतीयसर्गे धर्मराज वेदव्याससंवादः। युद्धाय गन्तव्यं वा समयपालनं कर्तव्यं वा। तदनन्तरं सः तत्र भवति। तदा शरदृतुः आगमिष्यति। शरदृतुवर्णनं चतुर्थसर्गे सर्वमपि शरदृतुवर्णनं। शरदृतुः नाम दसरा शरन्नवरात्रिसमयः। तादृशशरदृतुवर्णनम्। अर्जुनाय तत्र गन्तव्यमिति बोधयति। अतः पञ्चमसर्गः सर्वमपि हिमालयपर्वतवर्णनम्। कीदृशः हिमालयः भवति? किमर्थमित्येत् महाकाव्यं नाम 18 सर्गवर्णनं भवितव्यम्। 18 सर्गवर्णनं
अष्टादशवर्णनं तदा एव तत् महाकाव्यं भवति। तेलुगुभाषायां तदेव प्रबन्धं भवति यत्र अष्टादशवर्णनानि भवन्ति। नगर, अर्णव, शैल, ऋतु, चंद्र, सूर्य, चंद्रार्कोदय वर्णनम, उद्यान, सलिलक्रीडा, मधुपानम, तीर्थम, तदनन्तरं रथोत्सवः, नायिका नायकयोः प्रेम वृत्तान्त, शृंगार, दश, तदनन्तरं मंत्र, युद्धात् पूर्वं मंथनं करणीयम्, उद्धव बलराम संवादः तत्र, अत्रापि भीम युधिष्ठिर संवादः, मंथनं, मंत्र एकादश, द्यूत, विलासार्थं क्रीडा, विलासक्रीडा, तदनन्तरं दिग्विजयार्थ प्रयाण, दिग्विजय वर्णनं, प्रयाण वर्णनं, तदनन्तरम् आजी युद्धः, तदनन्तरं नायक अभ्युदयः, नायक विजयः, अभ्युदय नाम विजय, पंचदश, ओके। तदनन्तरं विप्रलम्भः, वियोगः, नायिका नायकयोः वियोगः, नायिका तत्र वर्तते, नायकः इदानीं युद्धरङ्गे वर्तते इति तेषां विरहवर्णनं। तदनन्तरं विवाहः, नायिका नायकयोः विवाहः, अन्ते कुमारोदयवर्णनं, पुत्रोत्पत्तिः इति अष्टादशवर्णनानि। श्लोकः तत्र वर्तते, नगरार्णव शैलर्तु चंद्रार्कोदयवर्णनम् उद्यान, श्लोकं राసుకోవాలి ఇది, नगरार्णव शैलर्तु चंद्रार्कोदयवर्णनम् उद्यान सलिलक्रीडा मधुपान रथोत्सवाः। తర్వాత मंत्र, द्यूत, प्रयाण, आजी, नायकाभ्युदयाः अपि, विप्रलम्भ, विवाहश्च, कुमारोदयवर्णनम्, एतानि यत्र वर्ण्यन्ते तत् महाकाव्यमुच्यते। यस्मिन् काव्ये एतानि अष्टादशवर्णनानि भवन्ति तत् महाकाव्यं भवति। तेलुगु भाषायां प्रबन्धं, मनुचरित्र, वसुचरित्र, विजयविलासं, तत्रापि पंचमहाकाव्यानि सन्ति। तानि पंचमहाकाव्यानि भवन्ति। श्रीकृष्णदेवराय अष्टदिग्गजैः कृतं पंचमहाकाव्यं। तथैव अत्र तु रघुवंशः, कुमारसम्भवः, शिशुपालवधः, भारविः। आगामि शुक्रवासरे नैषधम्, एतानि पंचमहाकाव्यानि, संस्कृतभाषायां पंचमहाकाव्यानि। अनेन भारविना किं कृतं, किरातार्जुनीयं। भारवेः पाकः कः, पाकः అని ఉంటుంది కదా, ద్రాక్షాపాకం, కదలీపాకం, నారికేళపాకం, ఆమ్రపాకం। एकवारं तिरुपति वेंकट कवीन् पृष्टवन्तः, भवतां पाकः कः नाम, भवताः कवितायां द्राक्षापाको भवति वा, नारिकेळ, भारवेः पाकः नारिकेळपाकः, नारिकेळपाकः। मलिनाथसूरिरेव कथयति, नारिकेळफलसंवितं वचः। नारिकेळं नाम उपरि तत् भवति पीचु, तदनन्तरम् अन्तः तत् फलं भवति, अन्तः पुनः नारिकेळं, तदनन्तरं जलं भवति। तावत्पर्यन्तं गमनं कर्तव्यं, तदा आस्वादः भवति। तदा तिरुपतिवेङ्कटकवि ते उक्तवन्तः, युष्माकं पाकः कः, ते उक्तवन्तः, अस्माकं पाकः स्वयं पाकः।
केचन निष्ठावन्तो ब्राह्मणाः किं कुर्वन्ति नाम अन्येषां हस्तेन हस्तस्पर्शं कृतम् अन्नं वयं न खादामः, स्वयं पाकं कुर्मः इति स्वयमेव तण्डुलान् दीयतां, सूपं दीयतां, शाकं दीयताम्, अस्माभिः पाकः क्रियते, स्वयं पाकः। अस्माकं तिरुपतिवेङ्कटकवलपि उक्तवन्तः अस्माकं पाकोपि स एव। स्वयं पाके किं भवति चेत् पवित्रता भवति, स्पृष्टास्पृष्टं न भवति तत्र, नाम मडि स्वयमेव तत्र शाकं सर्वं स एव करोति, अतः शुचिर्भवति। किन्तु रुचिः शुचिर्भवति किन्तु रुचिः तदेव अस्माकं कविता अपि शुचिः वर्तते, रुचिः नाम यदा प्रत्यहं ते कुर्वन्ति, ये कुर्वन्ति, यदि ते पाकं कुर्वन्ति चेत् ते जानन्ति कति पर्यन्तं लवणं दातव्यं, कारं कति दातव्यं, किं करणीयं, तस्य रुचिः कथं भवति, नारिकेलं दातव्यं वा किम् ते जानन्ति। अयं ब्राह्मणः गृहे पत्नी ददाति तत्र न करोति, यदि अन्यस्थलेषु गच्छति तदेव स्वयं पाकम् एकवारं द्विवारं त्रिवारं, रुचिः कथम् आगमिष्यति। अतः सा उक्तं शुचिर्भवति, अस्माकं कविता अपि शुचिः किन्तु रुचिः न जाने। प्रत्यहं वयं न कुर्मः किल, मम गृहे भवति चेत् पत्नी एव दास्यति, अन्येषु गृहेषु गम्यते चेत् तत्र तासु विश्वासः नास्ति, शुचिना दीयन्ते वा अशुचिना दीयन्ते वा न जानीमः किल। किमपि द्रष्टुं न, गृहे चेत् द्रष्टुं शक्यते, मणि कట్టుకుందా, తలస్నానం చేసిందా, తడి బట్ట కట్టుకుందా, నవారి 9 గదాల చీర కట్టుకుందా, బొట్టు పెట్టుకుందా, తల వెంట్రుకల నుంచి స్నానం చేసిందా లేదా ప్రతిరోజు, ఇవన్నీ చూసి అప్పుడు కానీ వంట వేస్తే తినేది కాదా। अन्यस्य गृहे गम्यते चेत् तां प्रति स्नानं कृतं वा इति एकं प्राणं ददाति। अत एव ते स्वयं पाकं कुर्वन्ति। महोदय, अस्माकं स्वयं पाकाय कल्पनं क्रियतां, तण्डुलानि दीयतां, सूपं दीयतां, शाकं दीयताम्, अस्माभिरेव तादृशमिति। किन्तु अस्य पाकस्तु नारिकेळपाकः, रघुवंशस्तु द्राक्षापाकः, शिशुपालवधस्तु कदलीपाकः। केवलम् उपरि त्वचा निर्मूलनं सर्वमपि भोक्तुं शक्यते। एवं रीत्या पाकाः भवन्ति, रसाः भवन्ति। अत्र रसः कः? किरातार्जुनीय वीररसः, वीररसः युद्धः वर्तते किल, किरातरूपिणा शिवेन सह अर्जुनस्य युद्धः। तत्रापि अनेक अस्त्राणां तत्र प्रयोगः वर्तते। पाशुपतप्राप्तिरपि अस्त्रप्राप्तिरपि वीररसमेव भवति। वीररसप्रधानमेतत् महाकाव्यमिति कृत्वा पुनः आगामि शुक्रवासरे नैषधं पञ्चममहाकाव्यं नैषधं विद्वदौषधमिति नैषधीयचरितं, सः अपि कलिकल्मषनाशकः वर्तते। नलस्य चरितं कलिकल्मषनाशकं भवति। ऋतुपर्णस्य चरितमपि, ऋतुपर्णः अपि तत्रैव आगमिष्यति। सः रथं शीघ्रं शीघ्रं चलति। यदि सः रथसारथी भवति किल, अश्वानि एवं धावनमेव, तादृशः ऋतुपर्णः। ऋतुपर्णस्य च कर्कोटकस्य नागस्य, कर्कोटकस्य नागस्य तत्र आरम्भः। दमयन्ती नलस्य च ऋतुपर्णस्य राजर्षेः कीर्तनं कलिनाशनम्। तादृशः महानुभावः नलचक्रवर्ती। तादृशकथां पुनः आगामि शुक्रवासरे पुनः शृणुमः। ओम सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। शांति शांति शांति।